अधिगम्य महेश येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वरुरचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तो भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टुपसंख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। गतकक्षायां अस्माभिः तरत्वमपोघः इति सूत्रमधीतं, तदनन्तरं बहुगणवतुडतिसंख्या इति एतत् सर्वमधीतं। बहुगणवतुडतिसंख्या इत्यत्र एकं वार्तिकम् इदानीं पाठनीयमस्ति। वार्तिकं किम्? अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य संख्यासंज्ञो भवति इति वक्तव्यं। किमर्थं? समास कन्विध्यर्थं। केषां केषां संख्यासंज्ञा अस्ति? बहुगण वतु प्रत्ययान्त शब्द डति प्रत्ययान्त शब्द। हाँ, वति प्रत्ययस्य डति प्रत्ययस्य प्रत्ययान्तस्य न। हाँ, प्रत्ययस्य। हाँ, वतु डति इति प्रत्ययस्य। अन्यत् लोके प्रसिद्धानां द्वित्रि इत्यादीनां खलु? हाँ, लोके प्रसिद्धानाम् एकद्वित्रि इत्यादीनाम् एवं बहुगण वतु डति इति एतेषां संख्यासंज्ञा सूत्रकारेण वर्णिता वर्तते। इदानीं वार्तिककारः एकं योजयति, वार्तिकं योजयति संख्यासंज्ञायां। किम्? अर्धपूर्वपदस्य इत्युक्ते तत्र कश्चन समस्तपदो विद्यते इत्यर्थः। तत्र अर्ध इति पूर्वपदस्य पूर्णप्रत्ययान्तस्य, पूर्णप्रत्ययान्तम् उत्तरपदं स्यात्, पूर्वपदम् अर्ध इति स्यात्, तस्य संख्या इति संज्ञा वक्तव्या। किं कारणं? समासविध्यर्थं कन्विध्यर्थं च। तस्य उदाहरणं दीयते अर्धपञ्चमशूर्पः इति। अर्धपञ्चमशूर्पः, अत्र अर्ध इति पूर्वपदं, पञ्चम इति पूर्णप्रत्ययान्तं पदम्। अर्धपञ्चम इति शब्दस्य किं वक्तव्यं? संख्यासंज्ञा भवति इति वक्तव्या। किमर्थं? समासविध्यर्थं। शूर्प इति पदेन सह समासः यथा स्यात् इत्येवमर्थम्। एवं कन्विध्यर्थं च इत्युक्तम्। अर्धं पञ्चमं येषाम् इति बहुव्रीहिः। तत्कृते किं भवति? अर्धपञ्चम इति पदं सिद्ध्यति। अर्धं पञ्चमं येषाम् इति अर्धपञ्चमम्। अर्धपञ्चमैः शूर्पैः क्रीतः तद्धितार्थे इति समासः। तत्र दिक्संख्यसंज्ञायाम् इत्यनुवृत्तेः, ततः संख्यापूर्वपदस्य द्विगुसंज्ञायां षट्पूर्वादन्यतरस्याम् इति ठञ् ऐ ठञ् च अध्यर्थपूर्वद्विगोर् लुक् अर्धपञ्चमः, अर्धपञ्चमशूर्पः एवम् अर्धपञ्चमकः इति एतत् सर्वं तत्र वृत्तौ वर्ण्यते। तत् कथम् आयाति एतत् सर्वं किमस्ति इति एकैकशः पश्यामः। अर्धपञ्चमः इति पदं साधनीयं पूर्वम्। अस्य अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य किं भवति? संख्यासंज्ञा भवति इति वक्तव्यम् इति वार्तिकम्। अर्ध इति पूर्वपदं स्यात्, पूर्णप्रत्ययान्तश्च उत्तरपदं स्यात्। तादृशस्य पदस्य अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य किं भवति? संख्यासंज्ञा भवति इति वक्तव्यम् इति उक्तं वार्तिकेन। कथं सिद्ध्यति? पञ्चानां पूरणः इति पञ्चमः। आङ्ग्लभाषायां फिफ्त् इति वदन्ति। फस्ट्, सेकेण्ड्, थर्ड्, फोर्त्, फिफ्त् इति यथा वदन्ति। पञ्चमः इत्युक्ते पञ्चानां पूरणः अयम्
यस्मिन् सति पञ्च इति संख्या पूर्णा भवति, परिपूर्णा भवति। अतः पूर्णः अयं। पूरणे, तस्य पूरणे डट् इति सूत्रम्। संख्यावाचकः शब्दात् पूरणे अर्थे डट् इति प्रत्ययो भवति। संख्यायाः पूरणे डट् इति न, तस्य पूरणे डट् इति सूत्रम्। तदनन्तरं षष्ठीसमर्थात् संख्यावाचकात् प्रातिपदिकात् पूरणे अर्थे डट् इति प्रत्ययो भवति। पञ्चन् इति प्रातिपदिकं संख्यावाचकं, तस्य पूरणः, पञ्चानां पूरणः इत्यस्मिन् अर्थे डट् इति प्रत्ययः भवति। तस्य अनन्तरं नान्तात् असंख्यादेर्मट् इति मडागमः विधीयते। कस्य? डट् प्रत्ययस्य। नकारान्तं पदं विद्यते वा? नान्त्, नान्तः, नकारान्तः विद्यते वा? संख्यापूर्वपदं वर्तते वा? अस्य पूर्वं काचित् संख्या वर्तते वा? अथवा अस्मात् पूर्वं पञ्चशब्दात् पूर्वं काचित् संख्या विद्यते वा? न विद्यते। न विद्यते। असंख्यादिः इति वक्तुं शक्यते वा? असंख्यादेः नान्तात् किं भवति? डट् प्रत्ययस्य मट् इति आगमः भवति। महोदय, पञ्च इति शब्दः तु संख्यावाचकः एव किल? सत्यं सत्यं। नान्तं पदं किं? पञ्चन्। पञ्चन्। संख्यादिः वर्तते वा? इदमेव संख्या। आम्। अस्मात् पूर्वं काचित् संख्या स्यात्। उदाहरणार्थम् एकपञ्च, द्विपञ्च, त्रिपञ्च एवं स्यात्। अवगतम्। संख्यादिं वर्जयित्वा, यस्य नकारान्तस्य पुरतः संख्या न स्यात्, तादृशेभ्यः नान्तेभ्यः किं भवति? डटः मडागमो भवति इति उच्यते। डट् प्रत्ययस्य, डट् इत्यस्य अकारः अवशिष्यते, तस्य मट् इति आगमः भवति। नान्तात् असंख्यादेः मट्, डटः मट् आगमो भवति। मट् प्रत्ययस्य, मट् आगमस्य किम् अवशिष्यते? मकारः। अनन्तरं किं भवति? स्वादिषु असर्वनामस्थाने इति सूत्रं वर्तते, तेन पूर्वस्य पदसंज्ञा भवति। एवं वा? स्वादिषु असर्वनामस्थाने परतः पूर्वस्य पदसंज्ञा इत्युच्यते। अस्य पञ्चन् इति प्रातिपदिकस्यैव पदसंज्ञा भवति स्वादिषु प्रत्ययेषु परतः। एवं च पञ्चन् इत्यस्य प्रातिपदिकत्वात् पदसंज्ञा भवति, तस्मात् किं भवति? अस्य नकारस्य लोपः भवति। न लोपः प्रातिपदिकान्तस्य इति। प्रातिपदिकान्तं यत् पदं नान्तं, तस्य किं भवति? नकारस्य लोपो भवति। पञ्चम, पञ्चमः, स्वादि उत्पत्तिः पञ्चमः इति शब्दसिद्धिर्भवति। अयं पूर्णप्रत्ययान्तः खलु? मः इति वर्तते, अयं मकारः पूर्णप्रत्ययान्तः अस्ति वा? एवं पूर्णप्रत्ययान्तः सिद्ध्यति। अर्धं पञ्चमं येषां, ते अर्धपञ्चमाः इति भवति, बहुव्रीहिसमासः। अर्धपञ्चमः के भवन्ति? अर्धपञ्चमाः के भवन्ति? अर्धं पञ्चमं येषां। इदानीं तैः अर्धपञ्चमैः शूर्पैः क्रीतः इति अर्धपञ्चमशूर्पः। कश्चित् पदार्थः अर्धपञ्चमैः शूर्पैः क्रीतो भवति, भवतु वा? इसका अर्थ क्या है? अर्धपंचमई, पंचमई इज फिफ्थ, अर्धपंचमा मतलब अर्धपंचमई का क्या मतलब हुआ? अर्धम पंचमई, अर्धम पंचमम येषां, पांचवा जो है वो आधा है जिसमें, पांचवा आधा है जिसमें, इसको
अर्धपंचमा कहते हैं। तो उसके द्वारा खरीदा गया, तो ऐसे जो शूर्प हैं उनसे खरीदा गया। इदानीं शूर्पस्य शूर्पः इत्युक्ते एकं निमिषम्, शूर्पादन्यतरस्यामिति अय् प्रत्ययः वा? मानं कश्चित् मानविशेषः। शूर्प इति सेर किलो ऐसे कहते हैं ना, तादृशं किमपि मानं। वो सूत्र परिमाणाख्यायां सर्वेभ्यः उस सूत्र में एग्जांपल दिया हुआ है। हाँ, शूर्प का उदाहरण दिया होगा। हाँ, 2.5 मोरा अंतन महोदय। हाँ, मोरा, हाँ सत्यं सत्यं 2.5 मोरा अंतन। हाँ, तैः क्रीतः, अर्धपञ्चमैः शूर्पैः क्रीतः। पूर्वं किमासीत्, धनेन व्यवहारः नासीत्, वस्तूनां क्रयः विक्रयश्च आसीत् पूर्वं, बार्टर सिस्टम् इति आसीत् पूर्वम्। एवम् अर्धपञ्चमैः शूर्पैः क्रीतः इति अर्धपञ्चमशूर्पः। इदानीम् अर्धपञ्चम इति पदस्य संख्यासंज्ञा वक्तव्या। अर्धपञ्चमैः शूर्पैः क्रीतः, क्रीतः इत्यस्मिन् अर्थे कश्चन प्रत्ययः भवति। तेन क्रीतम् इत्यस्मिन् अर्थे कश्चन प्रत्ययः भवति। क्रीतार्थे किं भवति, क्रीतः इति तद्धितार्थः। कृपया अष्टाध्यायी मध्ये पंचमाध्यायस्य प्रथमपादं पश्यन्तु, तत्र तेन क्रीतम् इति सूत्रं वर्तते। ह्यः अपि तत् संख्याया अतिशदन्तायाः कन् इति सूत्रे, सूत्रस्य व्याख्यानसन्दर्भे तत् सूत्रम् आगतमासीत् पूर्वस्यां कक्षायामपि। तेन क्रीतम् इति सूत्रं 36 पंचमाध्यायस्य प्रथमपादस्य 36 सूत्रं लब्धं वा? तेन क्रीतम् 37 इति अस्ति वा? हाँ स्यात्, मध्ये हाँ योगविभागः अस्ति, सत्यं सत्यं। तेन क्रीतम् अर्धपञ्चमैः शूर्पैः, तेन इति तृतीया समर्थम् उच्यते, तृतीयासमर्थः उच्यते। तृतीयासमर्थात् प्रातिपदिकात् क्रीतम् इत्यस्मिन् अर्थे प्रत्ययाः विधीयन्ते। अर्धपञ्चमैः शूर्पैः क्रीतः इत्यस्मिन् अर्थे कश्चन प्रत्ययः विधीयते। अत्र किम् उक्तमस्ति, 26तमं सूत्रं पश्यन्तु, 26 अथवा 27। शूर्पादयन्यतरस्याम् इति सूत्रं वर्तते। शूर्पादयन्यतरस्याम् इति सूत्रं वर्तते। तेन क्रीतम् इत्यस्मिन् अर्थे शूर्पान्तात् प्रातिपदिकात् अन्यतरस्याम् ऐ प्रत्ययो भवति, अन्यदा किं भवति, ठञ् प्रत्ययश्च ठक् प्रत्ययश्च भवति। इदानीं क्रीतः इति तद्धितार्थः, शूर्पादयन्यतरस्याम् इति वैकल्पिके ऐ विषये तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासः भवति। तद्धितार्थे किं भवति, तद्धितार्थे समासः भवति। अर्धपञ्चमशूर्प इति शब्दानां समासः, अर्धपञ्चम शब्दस्य शूर्पशब्देन सह समासः भवति। तद्धिते अर्थे क्रीतः इति तद्धितार्थः, तद्धितार्थे अर्धपञ्चमशब्दस्य शूर्पशब्दस्य च परस्परं समासः भवति। तद्धितार्थोत्तरपदसमाहारे च इति सूत्रम्। तद्धितार्थे उत्तरपदे समाहारे च किं भवति, समासः भवति। अत्र अर्धपञ्चमशब्दस्य अर्धपञ्चमैः शूर्पैः क्रीतः इत्यत्र
समासः सुलभः। तद्धितार्थे उत्तरपदे अनयोर्मध्ये समासः भवति, तत्र महान् क्लेशः नास्ति। परन्तु अत्र पूर्वपदस्य संख्या इति संज्ञा वक्तव्या। अर्धपञ्चम इति शब्दस्य संख्यात्वमस्ति वा? वस्तुतः नास्ति, वार्तिकात् विद्यते। इदानीम् अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य संख्यासंज्ञा भवति इति वक्तव्यम् इति वार्तिकात् अर्धपञ्चम इति शब्दस्य किं भवति? समस्ते पदे पूर्वपदस्य संख्या इति संज्ञा भवति। संख्या इति संज्ञा भवति। अस्ति वा एवं? संख्यासंज्ञा भवति। पूर्वपदस्य संख्यासंज्ञायां किं भवति? इदानीम् अर्धपञ्चमशूर्प इति पदस्य द्विगुः इति संज्ञा भवति। संख्यापूर्वो द्विगुः इति। अष्टाध्यायी विद्यते वा? सर्वे कृपया द्वितीयाध्यायस्य प्रथमपादस्य तद्धितार्थोत्तरपदसमाहारे च इति सूत्रं पश्यन्तु, अवलोकयन्तु एकवारम्। 2.1 द्वितीयाध्यायस्य प्रथमपादस्य 50तमं सूत्रं 50। दिक्संख्ये संज्ञायाम् इति वा? दिक्संख्ये संज्ञायां तस्य अनन्तरं तद्धितार्थोत्तरपदसमाहारे च इति सूत्रम्। तत्र तद्धितार्थोत्तरपदसमाहारे च इति सूत्रे तद्धितार्थे उत्तरपदे किं भवति? तद्धितार्थविषये किं भवति? दिक्संख्ये समस्येते इति उच्यते। दिग्वाचिपदम् एवं संख्यावाचि च पूर्वपदं किं भवति? समासं लभते इति सूत्रार्थः। अवगतं वा? तद्धितार्थः कः? क्रीतः इति तद्धितार्थः। तद्धितार्थे दिक्संख्ये समस्येते। दिक्संख्ये इति अनुवर्तते। दिग्वाची पदम् एवं संख्यावाचि च पदं किं भवति? समासं लभते इति उच्यते। इदानीम् अर्धपञ्चम इति शब्दस्य संख्या इति संज्ञा वस्तुतः नासीत् खलु? वार्तिकात् अर्धपञ्चम शब्दस्य संख्या इति संज्ञा भवति वार्तिकबलात्। अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य संख्यासंज्ञा भवति इति वक्तव्यं, संख्यासंज्ञा भवति इति वक्तव्यं। किमर्थं? समासविध्यर्थम्। इदानीं समासः भवति, दिक्संख्ये इति पदम् अनुवर्तते तत्र। कुत्र? तद्धितार्थोत्तरपदसमाहारे च इत्यस्मिन् सूत्रे। पूर्वपदस्य इदानीं संख्या इति संज्ञा भवति चेत् तदा तद्धिते अर्थे समासः भवति। अर्धपञ्चमशूर्प इति समासः भवति। तदनन्तरं समासः भवति। तदनन्तरं किं भवति? तत्र यदि पूर्वपदं यदि संख्यावाची अस्ति, संख्यासंज्ञकः अस्ति चेत् तदा किं भवति? द्विगु इति समासः, द्विगु इति संज्ञा अपि भवति। अर्धपञ्चमशूर्प इति पदे इदानीम् अर्धपञ्चम इति पूर्वपदम्, अस्य अर्धपञ्चम इति पूर्वपदस्य संख्या इति संज्ञा वर्तते। तद्धितार्थोत्तरपदसमाहारे च इति सूत्रात् समासः। तस्मिन् समासे जाते किं भवति? यदि पूर्वपदं संख्यावाची संख्यासंज्ञकश्चेत् तर्हि तस्य समस्तपदस्य द्विगु इति संज्ञा च भवति। एवं वा? संख्यापूर्वो द्विगुः इति। अवगतं वा? आम् महोदय। इदानीं तद्धिते अर्थे समासः जातः अर्धपञ्चमशूर्पः इति। तद्धितं वक्तुम् अयं तद्धितः भवेत् खलु? तद्धितार्थे समासः जातः अर्धपञ्चमशूर्पः इति। तदनन्तरम् ऐ इति प्रत्ययोऽपि भवति तद्धितः। तेन क्रीतम् अर्धपञ्चमैः शूर्पैः क्रीतम् इति अर्धपञ्चमशूर्प प्लस् ऐ इति एवं भवति। ऐ प्रत्ययः शूर्पात् ऐ अन्यतरस्याम् इति सूत्रम्।
शूर्पान्तात् प्रातिपदिकात् तेन क्रीतम् इत्यस्मिन् अर्थे ऐ प्रत्ययो भवति इति सूत्रार्थः। तस्य विकल्पेन भवति। अस्य द्विगुसंज्ञायां किं भवति? अध्यर्थपूर्वद्विगोः लुग् असंज्ञायाम् इति सूत्रम्। अधिपूर्वः अर्धपूर्वः यः द्विगुः किं भवति? अर्धपूर्वः अस्ति वा? अर्धपञ्चमशूर्प इत्यस्य द्विगुसंज्ञा अस्ति वा? आं महोदय। अर्धपूर्वश्च अस्ति, द्विगुसंज्ञकः अर्धपूर्वः अस्ति। किं भवति? अधि अर्धपूर्वद्विगुः द्विगोः किं भवति? तद्धितस्य लुग् भवति इति उच्यते। तेन अर्धपञ्चमशूर्पः इत्येव रूपम्। आर्धपञ्चम इति किमपि न भवति। ऐ प्रत्यये परे ङित्वात् अकारस्य वृद्धिर्भवति खलु। अर्धपञ्चमैः शूर्पैः क्रीतः इति आर्धपञ्चमशूर्पः इति स्यात् किमपि। तदिदानीं न भवति। द्विगुसंज्ञा अस्ति इति कारणेन अर्धपञ्चमशूर्प इति शब्दस्य द्विगु इति संज्ञा अपि अस्ति इति कारणेन किं भवति? अध्यर्थपूर्वद्विगोः विहितस्य प्रत्ययस्य लुग् भवति। अधिपूर्वस्य अर्धपूर्वस्य द्विगुसंज्ञकस्य अधिपूर्वकात् अर्धपूर्वकात् द्विगोः विहितस्य तद्धितस्य लुग् भवति इति सूत्रम्। अध्यर्थपूर्वद्विगोः लुक् असंज्ञायां संज्ञाविषये न। ऐ प्रत्ययस्य लुकि सति अर्धपञ्चमशूर्पः इति प्रातिपदिकम्। शूर्प इति तस्मात् सुबुत्पत्तिः अर्धपञ्चमशूर्पः इति। अवगतं वा? यदि इदं वार्तिकं न स्यात् इति मन्यामहे, अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य संख्यासंज्ञो भवति इति वक्तव्यमिति वार्तिकं नास्ति इति मन्यामहे, तदा समासोऽपि न भवति। वार्तिकाभावे शूर्पादयनित्रस्याम् इति विहितस्य अयः लुगपि न भवति। आर्धपञ्चमशूर्पः इति अनिष्टं रूपं किमपि आपद्येत। अत्र आदितः तावदत्र समास एव न भवति। यथा कथञ्चित् समासे साधिते अपि लुग् न भवति। अध्यर्थपूर्वद्विगोः लुगसंज्ञायाम् इति लुगपि न भवति। अवगतं वा? वार्तिकाभावे शूर्पादयनित्रस्याम् इति विहितस्य अयः लुग् न स्यात्। लुगभावे आदेरचः वृद्धिर्भवति। आर्धपञ्चमशूर्पः इति अनिष्टं रूपम् आपद्येत। इष्यते किम्? अर्धपञ्चमशूर्पः इति इष्यते। आर्धपञ्चमशूर्पः इति किमपि अनिष्टं रूपं स्यात्। अवगतं वा? एकवारम् इदम् अन्ततः पश्यामः। अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य संख्यासंज्ञो भवति इति वक्तव्यं। समासकन्विध्यर्थम् अर्धपञ्चमशूर्पः इति समासस्य उदाहरणम्। अर्धं पञ्चमं येषाम् इति बहुव्रीहौ कृते अर्धपञ्चमैः शूर्पैः क्रीतः इति तद्धितार्थे समासः। तत्र दिक्संख्यसंज्ञायाम् इत्यनुवृत्तेः ततः संख्यापूर्वस्य द्विगुसंज्ञायां शूर्पादयन्यतरस्याम् इति ऐ ठञ् च अध्यर्थपूर्वद्विगोः इति लुक् अर्धपञ्चमशूर्पः इति रूपम्। समासविध्यर्थम् इति तस्य उदाहरणम्। कन्विध्यर्थम् इत्यपि उक्तम्। समास कन्विध्यर्थम्। अर्धपञ्चमकः अर्धपञ्चमकः इत्यत्र बहुव्रीहिसमासः। बहुव्रीहिसमासस्य अनन्तरं किं भवति? अर्धपञ्चमकः। अत्र कः प्रत्ययः? कन् इति प्रत्ययः। कन् कीदृशः कन्? कन् प्रत्ययः केन सूत्रेण भवति? न जाने। संख्यायाः अतिशदन्तायाः कन्। अयं समासान्तः कप् प्रत्ययः नास्ति। बहुव्रीहिसमासे कृते कप् इति प्रत्ययः भवति खलु? समास का पूरा अध्ययन नहीं किया। हाँ एवं समासान्तः
बहुव्रीहि समासान्तः कप् इति प्रत्ययः प्रसिद्धः वर्तते। बहुव्रीहि समासस्य अनन्तरं कप् इति प्रत्ययः आसञ्जितो भवति, आसक्तो भवति। तत्र उदाहरणं गोधनकः, गोधनकः इति पदमेकं। गावः एव धनं येषाम् अथवा यस्य सः गोधनकः। अयङ्क इति प्रत्ययः कप् प्रत्ययस्य समासान्तात् बहुव्रीहि समासान्तात् कप् इति प्रत्ययो भवति। परन्तु अत्र अर्धपञ्चमकः इत्यत्र कप् प्रत्ययः नास्ति, संख्यायाः अतिशदन्तायाः कन् इति सूत्रात् अत्र कन् प्रत्ययः विधीयते। अर्धपञ्चमैः क्रीतः इति अर्धपञ्चमकः, संख्यायाः अतिशदन्तायाः कन् इति कन् प्रत्ययः भवति। समासविध्यर्थं कन् विध्यर्थं च इति। भवतु वा? इदानीं संख्या इति संज्ञा भवति। संख्यासंज्ञायां किं किं प्रयोजनं? संख्याप्रदेशाः, संख्यावंश्येन इति सूत्रमेकम्। अव्ययीभावसमासः विधीयते। संख्यावाची पूर्वपदं किं भवति? समासं लभते। कदा? अव्ययीभावसमासः। त्रिमुनिव्याकरणं सूत्रम् इदं प्रयोगं दृष्टं वा? मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च तत्र न। मंगलश्लोके किमस्ति? पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् एवं प्रणतोऽस्मि मुनित्रयम् मुनित्रयम् इत्यादि एवं त्रिमुनि इत्यपि वर्तते। त्रिमुनि त्रिमुनि व्याकरणं तत्र त्रिलोकी इत्यत्रापि वा? त्रिलोकी इत्यत्र न खलु? त्रिलोकी इति द्विगु द्विगु अस्ति खलु? द्विगु द्विगु समासः। तत्र त्रिमुनि व्याकरणं त्रिमुनिः इति न भवति। अत्र तु तावत् त्रि इति पूर्वपदमेव तत्र प्रधानभूतं तिष्ठति। मुनित्रयं मुनित्रयम् इत्यत्र तत्र त्रिशब्दस्य प्राधान्यं वर्तते वा? मुनित्रयं त्रिशब्दस्य प्राधान्यं वर्तते तत्रापि। एवम् अव्ययीभावसमासेऽपि त्रिशब्दस्य प्राधान्यम् अत्र। त्रिमुनिव्याकरणम् अत्र अव्ययीभावसमासविधाने संख्यावंशेन इति संख्या इति पदस्य संख्यासंज्ञकस्य प्रयोगः दृश्यते। एवं संख्यायाः अतिशदन्तायाः कन् इति कन् प्रत्ययः तावत् संख्यावाचकात् विधीयते। अत्रापि संख्याशब्दस्य संख्यासंज्ञायाः उपयोगः भवति। एवं संख्यैकवचनाच्च विप्सायां शस्प्रत्ययः गणशः बहुशः एकैकशः इति। संख्यायाः क्रियाभ्यावृत्तिगणने क्षम्यतां तत्र क्रिया इति मुद्रितं। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इत्यत्र संख्यायाः उपयोगः वर्तते। कृत्वसुच् प्रत्ययः भवति। एवं संख्याशब्दस्य संख्यासंज्ञायाः उपयोगः दृश्यन्ते। अवगतं वा? संख्याप्रदेशः एवम् अस्ति। इदानीं न दृश्यते वा किमपि? न दृश्यते।
इदानीं दृश्यते वा? हाँ दृश्यते। आम्। इदानीं श्नान्ता षट् इति सूत्रं चर्च्यते। श्नान्ता षट् पदविभागं कुर्वन्तु, नाम पदपरिचयं यच्छन्तु। श्नान्ता इति किं पदं? कीदृशं पदमिदं? शो च नो च अन्ता इति अस्ति वा? हा, तथा नाम स्त्रीलिङ्गं पदं वा पुल्लिङ्गपदं वा कीदृशं पदमिदं श्नान्ता इति? श्नान्ता स्त्रीलिङ्गं पदं। श्नान्ता रमा लता गीता इतिवत् श्नान्ता इति पदम्, आकारान्तं पदं। श्नान्ता षट्, शकारान्ता नकारान्ता इति श्नान्ता खलु? अन्तपदस्य द्वन्द्वान्ते द्वन्द्वादौ च विधीयमानं पदं किं भवति? किं द्वन्द्वान्ते? द्वन्द्वस्य अन्ते यत् पदम् अस्ति तत् तस्य अन्वयः कुत्र कुत्र भवति? प्रत्येकं पदम् अन्वयति। अन्तपदस्य श इत्यत्रापि अन्वयः भवति, न इत्यत्रापि अन्वयः भवति। शकारान्त नकारान्त इति अर्थः। शकारान्त नकारान्त षट् इति वा? आम्, षट् इति संज्ञा खलु? षट् इति संज्ञा वर्तते। पूर्वस्मात् सूत्रात् किम् अनुवर्तते? संख्या। इदं श्नान्त इति स्त्रीलिङ्गं, किम् अनुवर्तते? संख्या इति शब्दः। संख्या इति पदम् अनुवर्तते। श्नान्ता संख्या षट्, एवं वा? श्नान्ता इति विशेषणमस्ति वा? श्नान्ता इति विशेषणं संख्यायाः। एवम् इदानीं श्नान्ता संख्या षट् इति वर्तते। इदानीं संख्या इति पूर्वस्मिन् सूत्रे संख्या इति पदं किं वदति स्म? संज्ञां वदति स्म अथवा संज्ञनं प्रत्यायति स्म? संज्ञाबोधकं पदं खलु संख्या। तत् तथैव यदि अनुवर्तते, तत्पदं यदि अस्मिन् सूत्रे तथैव अनुवर्तते तर्हि कुत्र अन्वयः भवति? श्नान्ता षट्, अत्र संख्या संज्ञापदं किम्? षट् इति संज्ञापदं। संख्या इति यत् अनुवर्तते, क्षम्यताम्, संख्या इति पदं यद् अनुवर्तते तत्पदं संज्ञावाचकं पदं खलु? तस्य तथैव अन्वयः यदि भवति अत्र तर्हि षट् संख्या इति स्यात् खलु? शकारान्त नकारान्त षट्संज्ञकः संख्यासंज्ञकश्च स्यात् इति स्यात् अर्थः, तथा वा? एवमपि अर्थस्य सम्भवः वर्तते, अन्वयस्य सम्भवः वर्तते। तस्य संज्ञापदम् इति यदि बोधः नास्ति, केवलं पदम् अनुवर्तते, संख्या इति पदम् अनुवर्तते, अर्थविशेषः कश्चित् नास्ति। पूर्वस्मिन् सूत्रे संख्या इति पदं संज्ञावाचकम् आसीत्, अस्मिन् सूत्रे संज्ञावाचकम् इति किमपि नास्ति नियमः। तदा संख्या इति शब्दस्य श्नान्ता इति पदेन सह अन्वयः भवति, विशेषविशेषणभावः। एवं च उभयं सम्भवति, श्नान्ता संख्या इत्यपि अन्वयः कर्तुं शक्यते। श्नान्ता संख्या षट् संज्ञको भवति, शकारान्ता नकारान्ता या संख्या, या च संख्या लोके प्रसिद्धा या संख्या शकारान्ता नकारान्ता च सा किं भवति? षट्संज्ञां लभते इति सूत्रार्थः अपि वक्तुं शक्यते। अन्यथा अन्वयः कथं भवति? शकारान्ता नकारान्ता किं भवति? षट् संख्या च
षट्संज्ञां च लभते हम्म संख्यासंज्ञां च लभते इति। संज्ञाद्वयं लभते। संज्ञाद्वयं लभते इत्यपि सूत्रार्थः कर्तुं शक्यते। हम्म अनयोर्मध्ये कः ज्यायान्? श्नान्ता संख्या। तदेव ज्यायान्। कथं ज्ञायते? श्नान्ता इति आकारान्तपदेन वा? स्त्रीलिङ्गनिर्देशात्। श्नान्ता इति स्त्रीलिङ्गनिर्देशात्। नो चेत् सूत्रकारः किं कुर्यात्? श्नौ इति वदेत् खलु। श्नान्तौ इति वदेत्, श्नान्तौ षट् इति वदेत्। एवं वा? अथवा श्नान्ते पदे षट्संज्ञे भवतः इति एवं किमपि वदेत्। अन्यदपि कारणं वर्तते। किं तत् कारणम्? अत्र यदि संख्यायाः समावेशः इष्यते चेत्, अथवा संज्ञायाः क्षम्यतां, संज्ञायाः समावेशः इष्यते, षट्संज्ञा संख्यासंज्ञा च इति संज्ञासमावेशः इष्यते चेत् तर्हि सूत्रकारः किं कुर्यात्? षट् च इति वदेत्। श्नान्ता षट् च भवति। षकारान्ता नकारान्ता षट्संज्ञा चकारात् संख्यासंज्ञा च लभते इति वदेत् सूत्रकारः। षट् च इति न करोति सः। एवं वा? चकारस्य अकरणात् श्नान्ता इति स्त्रीलिङ्गनिर्देशात् च अत्र संख्या इति पदं श्नान्ता इति पदेन सह अन्वयं लभते। अवगतं वा? इदानीं वृत्तिं पश्यामः। का वृत्तिः? स्त्रीलिङ्गनिर्देशात् संख्या इति सम्बध्यते। श्नान्ता इति स्त्रीलिङ्गनिर्देशात् संख्या इति सम्बध्यते। सूत्रार्थः कः भवति? शकारान्ता नकारान्ता च या संख्या सा षट्संज्ञा भवति इति। अवगतं वा? शकारान्ता नकारान्ता च या संख्या सा षट्संज्ञा भवति इति वक्तव्यम्। अवगतं वा? आम् महोदय। तस्य उदाहरणं किं भवति? शकारान्तस्य तावत् शकारान्ताः तावत् किं भवति? उदाहरणं षट् तिष्ठन्ति, षट् पश्य। अत्र प्रातिपदिकं किं? षष् इति प्रातिपदिकं। षष् तस्य षट् इति संज्ञा भवति। शकारान्त संख्या अस्ति षष्, तस्य षट् इति संज्ञा भवति। नकारान्ताः तावत् पञ्चन् सप्तन् नवन् दशन् इति एवम् अस्ति। तेषां षट् संज्ञा पुनः भवति। पञ्च सप्त नव दश इति अनन्तरं भवति। उदाहरणसिद्धिं पश्यामः। षट् तिष्ठन्ति इति उदाहरणं प्रदर्शितम्। षट् तिष्ठन्ति, अत्र षष् इति प्रातिपदिकं नित्यबहुवचनान्तं खलु। अतः जस् एव भवति। सु औ इति एकवचनं द्विवचनम् अस्य न सम्भवति, केवलं बहुवचनान्तं तिष्ठति। षष् इति प्रातिपदिकात् जस्, अस्य षष् इति प्रातिपदिकस्य किं भवति? श्नान्ता षट् षट् संज्ञा भवति। षट् संज्ञायां सत्यां किं भवति? षड्भ्यो लुक् इति सूत्रम्। षट् संज्ञकेभ्यः उत्तरस्य जस् शसोः लुक् भवति इति सूत्रार्थः। तत्र सप्तमाध्यायस्य प्रथमपादस्य इदं सूत्रं। तत्र प्रायेण 30 स्यात्, तस्मात् पूर्वमेव स्यात् इदं।
द्वाविंशतितमं सूत्रम् 22 षड्भ्यो लुक् इति तत्र जस् शसोः शिः इति सूत्रं जस् शसोः शिः इति दृष्टं वा जस् शस् इति तत्र अनुवर्तते जश्शसोः इति अनुवर्तते जश्शसोः लुक् भवति कदा षड्भ्यः अत्र षट्संज्ञकः षट्संज्ञकं प्रातिपदिकं तस्मात् परस्य जसः लुक् भवति किं भवति लुकि जाते शश् इति पदं सुबन्तं पदम् एवं वा तस्य झलां जशोन्ते षड् झलां जश् जश् इत्युक्ते कः षकारस्य ज ब ग ड द इति भवति तत्र षकारस्य कः डकारः डकारः इदानीं तिष्ठन्ति इत्यत्र खर्वर्णः अस्ति वा ति तकारः करिच खरिच इत्यनेन चर्त्वं षट् तिष्ठन्ति एवं षट् पश्य इत्यपि अवगतं वा इदानीं नकारान्तस्य उदाहरणं महोदय अन्तिमं रूपं षट् एतस्य षट् इति संज्ञा अनयोः किं डिफरेन्स् इत्युक्ते षट् इति पदं षट् इति संज्ञा च अनयोर्मध्ये किमपि भेदः नास्ति षट् इति संज्ञा षट् इति पदमपि तत्र भेदः किमपि नास्ति तत्र अस्य पदस्य षट् इति संज्ञा अपि वर्तते संज्ञा वर्तते इति कारणेन जस् प्रत्ययस्य लुक् भवति षड् इति संज्ञा षट् पदस्य पञ्चन् नवन् तेषामपि षट् इति नकारान्तस्य नकारान्तस्य च यकारान्तस्य अपि षट् इति संज्ञा नकारान्तस्य अपि षट् इति संज्ञा भवति तस्य उदाहरणं पश्यामः पञ्चन् इति प्रातिपदिकं नकारान्त संख्या खलु नकारान्ता संख्या तस्य किं भवति श्नान्ता षट् इति षट् संज्ञा भवति पूर्वत् प्रक्रिया अत्र पञ्चन् जस् अस्य षट् संज्ञा वर्तते इति कारणेन षड्भ्यो लुक् इति अस्य जसः लुक् भवति लुकि सति पञ्चन् इति भवति तस्य प्रातिपदिकसंज्ञा अपि वर्तते पदसंज्ञा अपि वर्तते साधु तस्य न लोपः प्रातिपदिकान्तस्य इति न लोपः भवति पञ्च इति भवति रूपम् एवं सप्त नव दश इत्यपि अवगतं वा अवगतम् इदानीं संख्येते अनुवर्तनादेव तदन्तविधिलाभात् किमर्थम् अन्तग्रहणम् इति प्रश्नः संख्या इति वर्तते खलु संख्या श्ना इति वदेत् श्ना संख्या षट् श्ना संख्या षट् इत्यस्य को अर्थः स्यात् संख्यावाचक शब्दों में जो श और ना है श विशिष्ट संख्या न विशिष्ट संख्या क्या होगा ये तदंत विधि होगी कि नहीं नकारान्ता संख्या नकारान्ता च संख्या इति संख्या इति विशेषणस्य उपादानात् शकार संख्या इति अनुवर्तते तच्च विशेष्यं श्ना इति विशेषणं श्ना संख्या श्ना इति काचित् संख्या नास्ति खलु येन विधि तदन्तस्य एक्साक्ट्लि येन विधिः तदन्तस्य इति सूत्रबलादेव किं भवति तदन्त
शकारान्ता संख्या नकारान्ता संख्या इति सूत्रार्थः लभ्यते खलु विना अपि अन्तग्रहणं तत्र शकारान्ता संख्या षट्संज्ञका भवति नकारान्ता संख्या षट्संज्ञा भवति इति सूत्रार्थः सुलभः किमर्थम् अन्तग्रहणं करोति सूत्रकारः श्नान्ता इति किमर्थम् अन्तग्रहणं करोति इति प्रश्नः अवगतं वा श्ना संख्या षट् इति वदामश्चेत् शकारान्ता नकारान्ता संख्या इति येन विधिस्तदन्तस्य इत्यनेनैव अर्थ अन्तग्रहणलाभात् अन्तशब्दस्य लाभात् अन्तविधि तदन्तविधेः लाभात् किमर्थम् अन्तग्रहणम् इति प्रश्नः तदेव शकारनकारो विशेषणौ संख्या इत्यस्य तेन येन विधिस्तदन्तस्य इति शकारान्ता नकारान्ता या संख्या इत्यर्थलाभः सुलभः किम् अन्तग्रहणेन अतः अन्तग्रहणं करोति किमर्थम् अन्तग्रहणम् औपदेशिकार्थम् उपदेशे शान्ता उपदेशे नान्ता या संख्या इत्यर्थः इत्यर्थलाभाय उपदेशे उपदेशे एव शकारान्ता स्यात् उपदेशे एव नकारान्ता च स्यात् अवगतं वा उपदेशे एव शकारान्ता उपदेशे एव नकारान्ता तेन इह न शतानि सहस्राणि अत्र प्रातिपदिकं किं शतानि इत्यत्र शतानि इत्यत्र किं प्रातिपदिकं शत इति खलु शत इति प्रातिपदिकं नपुंसकलिङ्गे बहुवचने जस् तस्य षि इति आदेशः तदनन्तरं किं भवति नपुंसकस्य जलचः इति नुमागमः भवति नुमागमे सति इदानीं नुमागमः कस्य अङ्गस्य भवति शत इति अङ्गस्य अनुमागमः भवति शतम् इति प्रातिपदिकम् अथवा शतम् इति अङ्गम् इदानीं संख्यावाचकमस्ति वा शत इदानीं नकारान्तोऽपि वर्तते वा संख्यावाची नकारान्तम् इति कृत्वा नान्ता संख्या इति कृत्वा षट्संज्ञास्य भवति वा प्राप्नोति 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 अन्तग्रहणात् किं भवति उपदेशे यत् शकारान्तं नकारान्तं च शकारान्ता नकारान्ता च इति अर्थः सिद्ध्यति अयं तावत् अयं नकारस्तावत् उपदेशे नास्ति नुमागमे सति शतानि इति रूपं भवति सहस्राणि इत्यपि तथैव अवगतं वा यदि अत्र संख्यासंज्ञा स्यात् तर्हि किं स्यात् षि इति विभक्तेः लुक् स्यात् षड्भ्यो लुक् इति एवं वा तदिदानीं न भवति षड्भ्यो लुक् इति लुक् न भवति इह तेन इह न शतानि सहस्राणि अवगतं वा इदानीमेव यथा अत्र किमुच्यते अन्तग्रहणम् औपदेशिकार्थं नाम उपदेशे या शान्ता उपदेशे एव या नान्ता च इति उच्यते इदानीम् अष्टन् इति पदं वर्तते अष्टन् इति प्रातिपदिकम् अष्टन् इति प्रातिपदिकं तस्य किं भवति अष्ट शब्दात् अष्टन् इति प्रातिपदिकात् षष्ठी विभक्तिः बहुवचनं षष्ठी विभक्तौ बहुवचनं किं भवति कः प्रत्ययः आम् आम् अष्टन् प्लस् आम् इति अस्ति अष्टाध्यायीं कृपया पश्यन्तु तत्र सप्तमाध्यायस्य द्वितीये पादे इदं सूत्रं वर्तते तृतीये पादे इति वा द्वितीये पादे अष्टन आविभक्तौ इति सूत्रम् 84 लब्धं वा 84 7 to 84 7 to 84 तत्र विभक्तौ परतः विभक्तिः का अत्र आम् षष्ठी विभक्तेः आम्
तस्मिन् परतः अष्टन् इति प्रातिपदिकस्य किं भवति? आकारादेशो भवति। आकारादेशः कुत्र स्यात्? अष्टन् इत्यस्य अन्तादेशः अन्तस्य स्थाने भवति। इदानीं नकारस्य स्थाने आकारादेशः। इदानीम् अष्टा इति संख्या, एवं वा? अष्टा इति संख्या। इदानीम् इदं नान्तम् अस्ति वा? नान्ता संख्या इति वक्तुं शक्यते वा आकारादेशे जाते? न वक्तुं शक्यते। यदि अष्टा इति पूर्वं नकारान्तम् आसीत्, नकारान्ता संख्या आसीत् इयं, परन्तु इदानीं तत्र आकारादेशे जाते नान्तता नास्ति। अत्र नकारान्तता न विद्यते। संख्यावाची तु अस्ति, परं नान्तत्वं नास्ति। नान्ताभावे षट्संज्ञा भवति वा स्यात्? न स्यात्। यदि अष्टा इति आकारान्तस्य षट्संज्ञा न भवति चेत् तर्हि षट् चतुर्भ्यश्च इति सूत्रमेकं वर्तते। षट् चतुर्भ्यश्च इति सूत्रं कुत्र अस्ति? इदं सूत्रं सप्तमाध्यायस्य प्रथमपादे वर्तते। प्रथमे पादे पश्यन्तु 55। लब्धं वा? 7155। तत्र आमि सर्वनाम्नः सुट् इति सूत्रात् आमि इति अनुवर्तते। ह्रस्व नद्यापो नुट् इति सूत्रात् नुट् इति अनुवर्तते। षट् चतुर्भ्यः इति पंचमी विभक्तिः। षट् चतुर्भ्यः षट् सम्यकेभ्यः चतुर्शब्दाच्च किं भवति? आमः नुट् भवति। आमः नुट् भवति। इदानीम् अष्टा इति शब्दस्य षट्संज्ञा नास्ति वा अस्ति वा? आकारान्तत्वात् नास्ति खलु? नकारान्ता संख्या शकारान्ता च या संख्या इति अर्थः स्वीक्रियते चेत् तर्हि अत्र आकारान्ता संख्या इति कारणेन अष्टा शब्दस्य षट्संज्ञा न स्यात्। षट्संज्ञायाः अभावे षट् चतुर्भ्यश्च इति नुट् भवति वा? न भवति। इदानीम् अन्तग्रहणं कृतं। कुत्र? श्नान्ता षट् इत्यत्र अन्तग्रहणं कृतम्। अन्तग्रहणस्य किं कः अर्थः विपरीतः? यः उपदेशे नकारान्तः, उपदेशे च यः शकारान्तः इति। इदानीम् अष्टन् इति प्रातिपदिकम् उपदेशे कथमासीत्? नकारान्ता आसीत् खलु? नकारान्तं प्रातिपदिकम्। उपदेशे नकारान्ता संख्या अस्ति वा? अत्र अष्टा इति आत्वे कृते अपि उपदेशे अष्टा इति पदं कथमासीत्? अष्टन् इति आसीत्। उपदेशे अष्टन् इति आसीत्। विभक्तौ परतः आकारादेशः जातः, अतः अष्टा इति रूपम्। इदानीं तावत् अष्टा इति रूपं, परन्तु उपदेशावस्थायाम् अष्टन् इति नकारान्ता आसीत् संख्या। श्नान्ता षट् इत्यत्र अन्तग्रहणस्य औपदेशिकार्थम् इति व्याख्यानेन किं भवति? उपदेशे नकारान्ता अस्ति संख्या, अतः षट्संज्ञा भवति। इदानीं प्रसंगे अथवा प्रयोगसमकाले अस्य नकारान्तता नैव स्यात्। तथापि उपदेशावस्थायां नकारान्ता संख्या इति कारणेन अस्य षट्संज्ञा प्राप्नोति। षट्संज्ञायां सत्यां नुट् इति आगमः भवति आम् प्रत्ययस्य। षट् चतुर्भ्यश्च इति षट्संज्ञाम् उपजीव्य अत्र नुडागमः भवति। अवगतं वा? अष्टानाम् इत्यत्र नुट् भवति, नुट् सिद्ध्यति। अवगतं वा? अदर्वैस् अष्टाम् इति किमपि भवेत्। अष्टाम् इति स्यात्। सत्यं सत्यम्। अष्टाम् इति किमपि स्यात्, नुडागमः नैव स्यात्। अन्तग्रहणम् औपदेशिकार्थं तेन इह न भवति शतानि सहस्राणि। अष्टानाम् इत्यत्र नुड् भवति। एतदुभयम्
अन्तग्रहणम् उपदेशिकार्थम् उपदेशे शान्ता उपदेशे नान्ता या संख्या इत्यर्थलाभाय तेन इह न भवति शतानि सहस्राणि अष्टानि तत्र न भवति। अवगतं वा? आम्। षट्प्रदेशाः षड्भ्यो लुक् इत्येवम् आदयः। षड्भ्यो लुक् षट्चतुर्भ्यश्च इत्येतत् सर्वं षट्संज्ञकस्य प्रयोजनानि। अवगतं वा? अवगतम्। इदानीं डति च इति सूत्रं। डति च चकारात् किमनुवर्तते? चकारेण किं प्रार्थ्यते? षट् इति प्रत्यय, षट् इति संज्ञा प्रार्थ्यते। संज्ञा श्नान्ता षट् संज्ञा भवति, डति च षट् संज्ञा भवति, डति प्रत्ययस्य च षट् संज्ञा भवति। डति प्रत्ययस्य संख्या संज्ञा पूर्वसूत्रेण उक्ता अस्ति खलु, बहुगणवतु डति। तस्यैव डति प्रत्ययस्य इदानीं षट् इति संज्ञा अपि प्रार्थ्यते। डत्यन्ता च या संख्या सा षट् संज्ञा भवति इति वक्तव्यम्। डति प्रत्ययान्तस्य डति शब्दस्य संख्या इति संज्ञा पूर्वसूत्रेण उक्ता वर्तते, तस्यैव षट् संज्ञा अपि भवति इति वक्तव्यम्। डत्यन्ता या संख्या डति अन्त अत्र अन्तशब्दस्यापि अनुवर्तिर्वा वर्तते। डत्यन्ता च या संख्या सा षट् संज्ञा भवति इति वक्तव्यम्। उदाहरणं किं? कति तिष्ठन्ति, कति तिष्ठन्ति। कति शब्दः डति प्रत्ययान्तः खलु, किमस्संख्या परिमाणे डति च इति सूत्रम्। किम् इति प्रातिपदिकात् संख्यायाः परिमाणे इत्यस्मिन् अर्थे डति प्रत्ययो भवति इति दृष्टमस्माभिः खलु। तस्य डति प्रत्ययान्तस्य इदानीं षट् इति संज्ञा अपि भवति। तेन किं प्रयोजनं? षड्भ्यो लुक्। षड्भ्यो लुक्। कति शब्दात् जस् विभक्तिर्भवति, तस्य लुक् भवति। कतयः इति न भवति रूपं, कतयः तिष्ठन्ति इति रूपं न भवति। अवगतं वा? अवगतम्। कति तिष्ठन्ति, कति पश्य इति एतद् उदाहरणम्। अव्यय इव तस्य उपयोगं भवति खलु महोदय? अव्ययम् इव तस्य उपयोगं भवति। कति इति सर्वत्र कति एव भवति वा? कति इत्येव भवति। षड्भ्यो लुक् इति तस्य प्रयोजनं। न कतिभ्यः, कतीनां, कतिषु, एतत् सर्वमस्ति। कति कति जस् शस् अनयोः लुक् भवति। एतत् डति च इति सूत्रम्। इदानीं तक्तवतु निष्ठा, तक्तवतु निष्ठा इति सूत्रम्। अत्र महोदय डति च इति पूर्वस्मिन् सूत्रे एव किमर्थं तस्य ग्रहणं न जातं? श्नान्ता षट् अस्मिन्नेव सूत्रे तत्र डति च इत्यस्य ग्रहणं किमर्थं न अभवत्? श्नान्ता डति षट् इति किमपि तत्र श्नान्ता डति, वयं श्नान्ता डति इति एकं सूत्रं किमर्थं नोक्तम् इति? यतोहि तत्र अपि संख्या संज्ञा षट् संज्ञा च। सत्यं सत्यं सत्यं। तथा न कृतं। श्नान्ता डतिश्नान्ता इति किमपि डतिश्नान्ता षट् इति तादृशं किमपि सूत्रं किमर्थं न अभवत्? तथा न कृतं। विचित्रमेव। तत्र सूत्रस्य संख्यायामेव व्यत्यासः, किमपि अन्यत् व्यत्यासः नास्ति। एकं सूत्रं न्यूनं जायते तथैव, तावदेव। अन्यत् किमपि लाघवं नास्ति। सत्यं वा?
आम् सूत्र संख्यायां लाघवः एकं सूत्रं न्यूनं भवति तदेव प्रयोजनं किमपि लाघवं किमपि नास्ति आम् सत्यं स्पष्टता तु भवति इदानीं सूत्रस्य पृथक्करणेन पृथक् सूत्रकरणेन तावत् विस्पष्टता भवति असन्दिग्धता नास्ति एवम् एवम् एवं सत्यं सत्यम् अस्तु तक्तवतु निष्ठा इदानीं श्नान्ताषट् तस्मिन् सूत्रे श्नान्ता इति संज्ञा अपि विधायते किल तत्र कुत्र नास्ति श्नान्ताषट् इत्यत्र शकारान्ता नकारान्ता या संख्या संख्यावाचकाः इति संख्यावाचकाः ये शकारान्ता नकारान्ताः एवं डति डति संख्या अस्ति डति खलु बहुगणवतु डति इति संख्या संज्ञा अस्ति खलु एकं सूत्रं कर्तुं शक्यते एकं सूत्रं कर्तुं शक्यते तथा न कृतं विचित्रमेव एकं सूत्रं कर्तुं शक्यते तथा न कृतम् दति इति अस्य तु पूर्वमेव संज्ञा लब्धा परन्तु श्नान्ता for those इति एकं पदं वर्णयामः अधुना एव संख्या इति अनुवर्तते न तथा न श्नान्त बहुगणवतु डति इति एतेषां संख्या इति संज्ञा उक्ता खलु पूर्वमेव तस्मात् सूत्रात् संख्या इति पदम् अनुवर्तते अत्र डतिष्णान्ता षट् इति वदामश्चेत् डतिष्णान्ता संख्या या वर्तते सा षट्संज्ञकापि भवति इति वदामश्चेत् डत्यन्तानां शकारान्तानां नकारान्तानां संख्या संख्यावाचकानां षट् इति संज्ञा भवति इति सूत्रार्थः लभ्यते तत्र एकः किं सौकर्यं न भवति किं तत् सौकर्यम् इति चेत् तत्र अन्तशब्दस्य औपदेशिकार्थम् इत्युक्तं खलु आं महोदय श्नान्ता इत्यत्र अन्तग्रहणस्य किं प्रयोजनम् उक्तम् औपदेशिकार्थम् इत्युक्तम् इदानीं डति इति शब्दस्य योजने सति डत्यन्तानां शब्दानां षट्संज्ञा अपि भवति अत्र औपदेशिकार्थम् इति न भवति शक्यते अपि औपदेशिकार्थम् इति वक्तुं न शक्यते अन्तशब्दस्य प्रयोजनम् औपदेशिकार्थम् इति वक्तुं न शक्यते अत्र तावत् डति इति प्रत्ययः प्रत्ययग्रहणे तदन्तविधिर्न भवति संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति कारणेन डत्यन्तानां षट्संज्ञा भवति डति प्रत्ययस्य संख्यासंज्ञा भवति इति पृथक् व्यवहारः स्यात् अतः सूत्रकारः किं करोति डति इति शब्दं श्नान्ता इत्यस्मिन् न योजयति पृथक् सूत्रं करोति तेन अन्तशब्दस्य औपदेशिकार्थता स्थिता भवति अत्र डति इति शब्दस्य षट्संज्ञा अपि प्रार्थ्यते डति प्रत्ययस्य षट्संज्ञा अपि प्रार्थ्यते अतः डति इति या संख्या तस्य षट्संज्ञा भवति इति सूत्रार्थः लभ्यते अवगतं वा आं महोदय प्रष्टव्यं किमपि अस्ति वा अग्रे चलामः तक्तवतु निष्ठा इति सूत्रं तत्र क्तप्रत्ययः बहुभिः सूत्रैः विहितः वर्तते खलु क्तप्रत्ययस्य विधायकं सूत्रमेकम् उच्यतां स्मर्यते चेत् क्त इति न न न तत्र तु अर्थविशेषः नपुंसके भावे क्तः साधु नपुंसके भावे क्तः इति प्रत्ययः भवति नपुंसके भावे क्त इति प्रत्ययः भवति एवं ईतः क्तः इति सूत्रं
हाँ एवं क्तिच् क्तौ च संज्ञायां क्तिच् प्रत्ययः क्तप् प्रत्ययश्च संज्ञायां विषये भवति। एवं निष्ठा भूते अर्थे भूते काले निष्ठा संज्ञको तक्तवतु प्रत्ययो भवतः। एवं च क्त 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 इति वर्तते सर्वत्र। क्तवतु प्रत्ययः तावत् एकेनैव विधीयते निष्ठा इति सूत्रेण। एवं वा? इदानीं प्रश्नः आयाति किम् एतेषां सर्वेषामपि क्तप्रत्ययानां क्तवतु प्रत्ययस्य च निष्ठा संज्ञा भवति वा न वा? अत्रापि क्तप्रत्ययः नपुंसके भावे क्तः इति क्तप्रत्ययस्य निष्ठा इति संज्ञा अस्ति वा न वा? ईतः क्तः इति सूत्रात् विहितस्य क्तप्रत्ययस्य निष्ठा संज्ञा अस्ति वा न वा? क्तिच् क्तौ च संज्ञायाम् इति सूत्रात् विहितस्य क्तप्रत्ययस्य निष्ठा इति संज्ञा अस्ति वा न वा इति प्रश्नः आयाति। अथ केन विहितयोः तक्तवत्वोः एषा संज्ञा विधीयते? उच्यते तक्तवतु इति अनया संज्ञया विहितयोः एव ग्रहणम्। तक्तवतु इति तक्तवतु अत्र अस्ति वा? तक्तवतु निष्ठा इति। अत्र कस्य क्तप्रत्ययस्य ग्रहणम् इति चेत् अनया संज्ञया विहितयोः एव ग्रहणम्। निष्ठा इति संज्ञाम् उच्चार्य यत्र क्तप्रत्ययः विधीयते यत्र क्तवतु प्रत्ययश्च विधीयते तयोरेव ग्रहणम्। अन्यत्र विहितस्य क्तप्रत्ययस्य निष्ठा इति संज्ञा नास्ति। अवगतं वा? तक्तवतु इति अस्मिन् सूत्रे तक्तवतु इति अनया संज्ञया विहितयोरेव ग्रहणम्। नाम यत्र निष्ठा इति पदम् अस्ति तावत् निष्ठा इति सूत्रम् एकं वर्तते। निष्ठा इति भूतकाले विधीयते। भूतकाले निष्ठासंज्ञको प्रत्ययो भवतः धातोः इति सूत्रार्थः तत्। निष्ठासंज्ञाम् उपयुज्य यत्र तक्तवतु प्रत्ययो विधीयेते तयोरेव तक्तवतोरेव किं भवति? निष्ठा इति संज्ञा भवति। तर्हि इतरेतराश्रये दोषः भवति। इतरेतराश्रये दोषः स्मर्यते वा? यदि संज्ञया विधानं विहितयोश्च संज्ञा तर्हि इतरेतराश्रयः दोषः भवति। कथं? निष्ठा इति संज्ञा वर्तते एवं वा? अथवा निष्ठा इति सूत्रं वर्तते। निष्ठा इति सूत्रात् यौ तक्तवतु विधीयेते तयोः तक्तवतु निष्ठा इति सूत्रेण निष्ठा इति संज्ञा भवति। एवं वा? तक्तवतु निष्ठा इति सूत्रात् एषा अथवा ययोः संज्ञा विधीयते तयोरेव निष्ठा इति सूत्रेण विधानं भवति। एवमस्ति वा? इदानीं निष्ठा इति सूत्रं पश्यन्तु। कुत्र अस्ति तत् सूत्रं? तृतीयाध्यायस्य द्वितीये पादे भूते अधिकारे वर्तते तत् सूत्रम्। किं वदति तत् सूत्रम्? भूतकाले धातोः निष्ठासंज्ञकः विधीयते। निष्ठासंज्ञकः परो भवति। निष्ठासंज्ञकः कः? क्तप्रत्ययः क्तवतु प्रत्ययः च। एवं वा? निष्ठासंज्ञकः भवति इति उच्यते। निष्ठा इति सूत्रात् यौ विधीयेते तयोरेव तक्तवतु निष्ठा इति सूत्रेण निष्ठा इति संज्ञा भवति। यावत्पर्यन्तं विधानं न भवति तावत्पर्यन्तं संज्ञा न भवति। अवगतं वा? उदाहरणं पश्यामः। अन्यत्र उदाहरणं पश्यामः। इदानीं कर्मणि अण्
कर्मणि अण् इति एकं सूत्रम्। अथवा इदं मास्तु, अन्यत् पश्यन्तु, कुत्र षि-सर्वनामस्थानं, षि-सर्वनामस्थानम् इति सूत्रं वर्तते। को अर्थः तस्य? शी प्रत्यय को सर्वनामस्थान संज्ञा होता है। जहाँ जस को शी होता है, शी राइट? न हाँ, जस और शस, जस शस इति अनयोः प्रत्ययोः शी इति आदेशो भवति खलु। तस्य शी इत्यस्य किं भवति? सर्वनामस्थानम् इति संज्ञा भवति। शी इति आदेशः कुत्र विधीयते? जस्शसोः शी। अन्यस्मात् सूत्रात् शी इति आदेशः आदिष्टस्य शी इत्यस्य अन्येन सूत्रेण संज्ञा। एवं वा? आदेशविधानवेलायां कुत्र जस् शसोः शिः इति आदेशविधानवेलायां संज्ञायाः प्रवेशः अस्ति वा? सर्वनामस्थानम् इति संज्ञायाः प्रवेशः अस्ति वा? उपयोगः अस्ति वा? न। जस् शस् इति अनयोः स्थाने शी इति आदेशो भवति, तावदेव खलु। जस् शस् इति अनयोः स्थाने शी इति आदेशो भवति। सर्वनामस्थानम् इत्यस्य कोऽपि उपयोगः नास्ति। आदेशे जाते इदानीं शी इति अस्ति, तस्य सर्वनामस्थानम् इति संज्ञा भवति, तत्र कश्चन क्लेशः नास्ति। एवं वा? एवं धातोः क्तप् प्रत्ययो भवति भूते, धातोः क्तवतु प्रत्ययः भवति भूते इति विधानात् अनन्तरम् एवं विहितानाम् अथवा एवं विहितयोः तक्तवतु प्रत्ययोः किं भवति? निष्ठा इति संज्ञा भवति इति वदामश्चेत् तर्हि क्लेशः नास्ति। एवं वा? सूत्रकारः किं करोति? तक्तवतु निष्ठा इति तप्रत्ययस्य तवतु प्रत्ययस्य च निष्ठा इति संज्ञां शास्ति। एतां संज्ञाम् उपयुज्य यत्र एतौ विधीयेते तयोरेव इयं संज्ञा इत्यपि वदति। निष्ठा इति संज्ञा पूर्वं सिद्धा भवेत्, तदनन्तरम् एतां संज्ञाम् उपजीव्य अत्र निष्ठा इति सूत्रात् तक्तवतु प्रत्ययानां विधानं भवेत्, तक्तवतु प्रत्ययोः विधानं भवेत्। सूत्रकारः किं करोति? अत्रापि निष्ठा इत्येव शास्ति विधानसन्दर्भे। निष्ठा इति संज्ञाम् उपजीव्य तक्तवतु प्रत्ययानां विधानं, संज्ञा च तदनन्तरं भवति। तक्तवतु प्रत्ययोः निष्ठा इति संज्ञा, ताम् उपजीव्य निष्ठा इति विधानं, विधानम् उपजीव्य संज्ञा, संज्ञाम् उपजीव्य विधानम्। एतद् इतरेतरम् आश्रितं भवति। यावत्पर्यन्तं संज्ञा सिद्धा न भवति तावत्पर्यन्तं विधानं न भवति। यावत्पर्यन्तं विधानं न भवति प्रत्ययोः तावत्पर्यन्तं संज्ञा च न भवति। कयोः निष्ठा संज्ञा भवति इति चेत् निष्ठा इति सूत्रात् यत्र तक्तवतु विधीयेते तयोः इति वदति। तत्र गच्छामः। अरे निष्ठा इति सूत्रं भवान् किं शास्ति? भूते काले धातोः निष्ठा इति संज्ञकः प्रत्ययः भवेत्। अरे निष्ठा यावत्पर्यन्तं भवान् क्तप्रत्ययं तवतु प्रत्ययं न शास्ति तावत्पर्यन्तम् अस्मात् सूत्रात् निष्ठा इति संज्ञा न भवति इति सूत्रार्थः तस्य। अत्र सूत्रे संज्ञासूत्रे च का अर्थः? यावत्पर्यन्तं निष्ठा इति सूत्रात् प्रत्ययस्य विधानं न भवति तावत्पर्यन्तं तक्तवतु प्रत्ययानां निष्ठा इति संज्ञा नास्ति इति वदति। एवं च इतरेतराश्रयः दोषः भवति। इतरेतराश्रयः दोषः यदा भवति तदा शास्त्रं न प्रकल्पते। इस पॉइंट को हिंदी में एक बार बता सकते हैं? हाँ हाँ अवश्य। ये इतरेतराश्रय इस सूत्र के द्वारा जो तक्तवतु प्रत्यय विधान होंगे, हाँ, उन्हीं तक्तवतु प्रत्ययों का निष्ठा ये संज्ञा होगी।
इस संज्ञा के द्वारा इस संज्ञा को उपजीवित करके जहां पर निष्ठा इस सूत्र से तक्तवतु प्रत्ययों का विधान होगा, उन्हीं प्रत्ययों का ये संज्ञा विधान करेगा। तो हमने ये देखा कि यहाँ निष्ठा संज्ञा जब तक निष्ठा इस शब्द को लेकर जहां पर तक्तवतु का विधान करे वहां पर ये संज्ञा सूत्र जाता है। हम गए वहां पर निष्ठा इस सूत्र में और हमने यहाँ देखा कि यहाँ तो साक्षात निष्ठा का ही वर्णन है, यहाँ सिर्फ निष्ठा इतना ही पद है। तो देखा कि भूतकाल में निष्ठा प्रत्यय होंगे, ये कह दिया उन्होंने। निष्ठा क्या है? अभी तो ये विधान ही नहीं किया इसने। ये जब तक विधान करेगा उसके बाद ये निष्ठा संज्ञा करेगा। जब तक ये संज्ञा नहीं होगा तब तक ये विधान नहीं कर पाएगा। निष्ठा ये संज्ञा किसका है? ये नाम किनको दिया गया है? क्त और तवतु प्रत्ययों का दिया गया है। हाँ? और यहाँ पर तक्तवतु का क्या मतलब हुआ? ये एक अन्यत्र विहित तक्तवतु नहीं बल्कि निष्ठा इस सूत्र के द्वारा विहित जो तक्तवतु। अरे जब तक आप संज्ञा ही नहीं देंगे तब तक ये विधान क्या करेगा? और जब तक ये विधान नहीं करेगा तब तक ये संज्ञा नहीं करेगा। तो ये इतरेतर आश्रित हो गया, इसको आश्रित होकर ये और इससे आश्रित ये, तो ये इतरेतर आश्रय दोष हो जाएगा। जब इतरेतर आश्रय दोष है तो वो शास्त्र में उसका स्थान नहीं है, शास्त्र से उसका कोई प्रकल्पन नहीं होगा, कोई व्यवस्था नहीं होगी। इतरेतराश्रय दोष जहां पर होगा तो कोई व्यवस्था नहीं होगी। इतरेतराश्रयाणि कार्याणि न प्रकल्पन्ते। अतः तस्य निरासः करणीयः भवति। इतरेतराश्रय दोषस्य निरासः कथं करोति? इतरेतराश्रय दोषः तावत् नास्ति। कथं? भाविनी संज्ञा विज्ञानात्। भाविनी संज्ञा का मतलब क्या है? भाविनी संज्ञा इत्यस्य कः तात्पर्यः? होने वाली। हाँ, तद्यथा कश्चित् कञ्चित् तन्तुवायम् आह किमाह अस्य सूत्रस्य शाटकं वया इति। अवगतं वा? तन्तुवायः कः? वीवर्। तं गत्वा तन्तुवायगृहं गत्वा तन्तुवायम् आह कश्चित्। हस्ते तस्य किमस्ति? सूत्रमस्ति, थ्रेड् अस्ति। गत्वा तन्तुवायम् आह किमिति? अस्य सूत्रस्य शाटकं वया। शाटकं मतलब? शाटकम् इत्युक्ते वस्त्रमेव। वस्त्रं वया इति। सः तन्तुवायः पश्यति किमिति? यदि शाटकः न वातव्यः अथ वातव्यः न शाटकः, खलु? आपने धागे दे दिए और कहा कि इसका कोई कपड़ा बनाओ। कपड़ा तो किसका है? कपड़ा ये नाम किसका है? जो बुना है वो। एग्जैक्ट। जो बुना ही ना हो उसको कपड़ा ये नाम कैसे दिया हमने? जैसे हम लोग जाकर एक कपड़ा देकर इसका शर्ट सिल देना इसको कह देते हैं, है ना? पैंट सिल देना और या शर्ट कर देना इसको, एवं कहें। अगर शर्ट है तो सिलना क्या है? अगर सिला ही ना हो उसको शर्ट कैसे कहें? एवमेव अत्र यदि सूत्रं दत्वा सः किं वदति? अस्य सूत्रस्य शाटकं वया इति वदति। स तन्तुवायः पश्यति, अरे शाटकम् इत्युच्यते शाटकं वया इति वदति भवान्। अत्र तावत् यदि शाटकः अस्ति चेत् तर्हि किं वातव्यम्? वातव्यः कः? यदि वातव्यः इदानीम् उतः एव नास्ति, वातव्यः अयम्। यदि वातव्यः तावत्पर्यन्तम् अस्य शाटकः इति संज्ञा नास्ति, तस्य सूत्रस्य शाटकम् इति संज्ञा अस्ति वा?
शाटक इति संज्ञा सूत्रस्य नास्ति, सूत्रस्य न भवति। थ्रेड् वस्त्रं न भवति खलु, सूत्रं वस्त्रं न भवति, शाटको न भवति सूत्रं। सूत्रं दत्वा शाटकं वय इति कथं? यदि शाटकम् उतस्य एव शाटक इति संज्ञा। अतः सः शाटकः वातव्यः इति विप्रतिषिद्धम्। अतः सः कथं मन्यते, कथम् अवगच्छति सः तन्तुवायः? समन्ये समन्ये वातव्यः यस्मिन् उते शाटकः इत्येतद् भवति। स वातव्यः यस्मिन् उते शाटक इति एतद् भवति। धागे को वो करो जिसके करने के बाद उसको वस्त्र कहेंगे। धागे देकर वस्त्र बुन लेना, इसका मतलब क्या होगा? इस धागे को वो करना जिसके करने के बाद उसको शाटक ये नाम आए, वस्त्र ये नाम आए उसका। अवगतम वा? हाँ, तो अभी शाटक बुना नहीं है, हाँ, आगे जो बनेगा उसका नाम शाटक होगा। तो उस संज्ञा को, उस नाम को हमने पहले ही कह दिया, उसके बनने से पहले ही कह दिया। हाँ, शाटकः इति संज्ञा नास्ति, हाँ, उतस्य अनन्तरं भवति, उते सति शाटक इति संज्ञा भवति। इदानीं सूत्रं दृष्ट्वा सूत्रस्य एव शाटक इति संज्ञां शास्ति। तेन सः तन्तुवायः कथम् अवगच्छति? अयं वातव्यः यस्मिन् उते शाटकः इति एतत् संज्ञा भवति यस्य। उते इति किं महोदय? उते इति किं पदम्? उतः शाटकं वय धातोः सम्प्रसारणे कृते उते। प्रत्ययान्त खलु? हाँ, सत्यं सत्यं, तप्रत्ययः। यस्मिन् उते, जिसके सीलने पर, सिलाई करने के बाद, यस्मिन् उते शाटकः इत्येतद् भवति। एवम् अत्रापि तद्वदत्रापि निष्ठा इति सूत्रं वर्तते। कुत्र? प्रत्ययाधिकारे। तत्र कः अर्थः अस्य इति चेत्, तौ भूतकाले भवतः, तौ प्रत्ययौ भूतकाले भवतः ययोः विहितयोः निष्ठा इति एषा संज्ञा भविष्यति। अवगतं वा? अभी इतरेतराश्रय दोष नहीं है। ऐसा प्रत्यय होगा इस सूत्र से, भूतकाल में ऐसा प्रत्यय होगा जिसके होने पर निष्ठा ये नाम मिलेगा इन लोगों का। अवगतं वा? अवगतम्। तौ भूतकाले भवतः ययोः विहितयोः निष्ठा इति एषा संज्ञा भविष्यति अग्रे। अतः भाविनी संज्ञा विज्ञानात्। अवगतं वा? नाम महोदय, अत्र इति संज्ञा विधायकं सूत्रम् अस्ति, अग्रे प्रत्ययविधानम् अस्ति वा? तद्वत् अत्रापि, अत्र इत्यत्र कुत्र? निष्ठा इति सूत्रे, प्रत्ययविधानसूत्रे। एवं प्रत्ययविधानसूत्रे, निष्ठा इति प्रत्ययविधानसूत्रे, तौ भूतकाले भवतः ययोः विहितयोः तक्तवतु निष्ठा इति सूत्रात् निष्ठा इति एषा संज्ञा भविष्यति। यावत्पर्यन्तं विधानं न भवति तावत्पर्यन्तं संज्ञा न प्राप्नोति। नाम तौ विधीयेते ययोः विहितयोः निष्ठा इति संज्ञा भविष्यति अग्रे। अवगतं वा? अगर आगे जाके निष्ठा संज्ञा होने वाली है तो यहाँ क्यों बताई? नहीं, निष्ठा सूत्र से प्रत्यय का विधान होगा। ओके। कैसे प्रत्ययों का विधान होगा? अण् होगा, कप होगा, या नुल होगा, त्रिच होगा, क्या होगा? तो ऐसे प्रत्यय का विधान होगा जिसके होने पर उसको बाद में निष्ठा ये संज्ञा होगी।
निष्ठा संज्ञा कैसे किनको होगी? क्त और तवतु प्रत्ययों का। तो इस सूत्र में क्या अंदाज किया जाएगा? तो इस सूत्र के द्वारा त और प्रत्यय, त और तवतु प्रत्यय का विधान हुआ है, ये अंदाज किया जाएगा। ओके, अवगतं वा? लूप् सदृशं भवति किल महोदय? किं? लूप् सदृशं। एवम् एवं, सत्यं सत्यं। तथैव तथैव। सर्कल सर्कल। अवगतं वा? इदानीं सूत्रार्थं पश्यन्तु। तक्तवतु प्रत्ययौ निष्ठासंज्ञो भवतः। उदाहरणं कृतः कृतवान्। किं किं जातमत्र? कृतः इत्यत्र किं किं प्रक्रिया प्रक्रिया उच्यताम्। तप्रत्ययः, तदनन्तरं कृ इत्यस्य गुणः भवति वा? न किङिति। किङिति च गुणनिषेधः, कित्वात् गुणनिषेधः, कृतः इत्येव रूपम्। कृतवान् इत्यत्रापि तवतु प्रत्ययः कृतवत् प्रातिपदिकम् इति भवति। उगित् कार्याणि सर्वाणि भवन्ति। उगितचो सर्वणि। एवं च कृतवान् इति रूपम्। भुक्तः भुक्तवान्। अत्र कः धातुः? भुज इति। भुज इति धातुः। भुज धातोः क्तप्रत्ययः। जकारः ककारं जकारस्य स्थाने ककारादेशः गुणनिषेधे झलि परतः चवर्गस्य कवर्गादेशो भवति। जकारस्य गकारः, तदनन्तरं खरिचा इति ककारः। भुक्तः भुक्तः भुक्तवान्। गुणनिषेधः अपि पूर्ववत्। पुगन्तलघुपथस्य च इति गुणे प्राप्ते इति च इति निषेधः। अन्य सर्वं समानं। भुक्तः भुक्तवान्। ककारः क्तप्रत्यये ककारः किमर्थं कृतः? गुणनिषेधार्थं। गुणनिषेधः, उपधा लोपः, एवं सर्वं। निष्ठाप्रत्ययस्य ककारस्य इत्संज्ञायां सति आकारलोपः क्वचित् जायते, ईकारप्राप्तिः क्वचित् भवति। इत्कार्यम्। उपधायां नकारः यदि विद्यते तर्हि तस्य लोपः भवति। एतत् सर्वं भवति। उकारः क्तवतु इत्यत्र उकारः किमर्थम् इति चेत् उगित् कार्यार्थम्। उगित् कार्यार्थः उकारः। उगित् कार्यस्य सर्वनामस्थाने इति नुम्। ओके ओके ओके। उगितचां सर्वनामस्थाने इति नुम्। तत्सर्वम् उगित् कार्यम्। अवगतं वा? निष्ठा इति संज्ञायाः किं किं प्रयोजनं? कुत्र कुत्र निष्ठा इति शब्दस्य उपयोगः करोति सूत्रकारः? श्वीदितो निष्ठायाम्। श्वी इति धातुः, अन्यत् ईदित्, ईकारः इति यस्य, तेभ्यः निष्ठाप्रत्यये परतः किं भवति? निष्ठायाम् इडागमो न भवति इति इण् निषेधः क्रियते। ईन्धी दीप्तौ इति धातुः। इन्धी दीप्तौ ईकारः इत् अस्ति। अतः इडागमः न भवति। प्र उपसर्गपूर्वस्य प्र इन्ध प्रेद्ध इति भवति तस्य रूपम्। प्रेद्धः प्रेद्धवान् इति रूपं तस्य। एवं अर्थः किं? प्रेद्धः इति वा? प्रेद्धः इत्यस्य दीप्तः इति, प्रकर्षेण दीप्तः इति प्रेद्धः। रदाभ्यां निष्ठातो नः पूर्वस्य च दः, तत्सूत्रमपि स्मर्यते इति मन्ये। भिदधातोः भिन्नः, मिदधातोः मिन्नः मिन्नवान्, भिन्नः भिन्नवान्। रकारदकाराभ्याम् उत्तरस्य निष्ठाप्रत्ययस्य तकारस्य, निष्ठासंज्ञकस्य क्षम्यतां, निष्ठासंज्ञकस्य तकारस्य नकारादेशो भवति। पूर्वस्य दकारस्य
पूर्वस्य च दः नकारः दकारस्यापि नकारः उत्तरस्य क्तप्रत्ययस्यापि नकारः एवं छिद छिन्न भिद भिन्न हाँ एवं बहुत्र निष्ठाशब्दस्य उपयोगं करोति निष्ठासंज्ञा उपयुज्यते निष्ठासंज्ञा उपयुज्यते बहुत्र इत्यादयः एवं च तक्तवतो निष्ठा इदं सूत्रं सम्पन्नं तक्तवतो निष्ठा समापयामः वा प्रष्टव्यं किमपि अस्ति वा तक्तवतो निष्ठा न हाँ कस्मिन् अर्थे भवति कदा भवति कुत्र भवति इति यदा तत्तत् सूत्रं भवति तदा वर्णयामः तप्रत्ययः कुत्र कुत्र भवति कस्मिन्